गुञ्जा निर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकपालख्गलतिके रम्ये मुदा बिव्रतीं नृनां श्रीमुखीं शवासनगतां श्री सर्वदा सम्पदः गुञ्जा निर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यां मृकपालकड्गलतिके रम्ये मुदा बिव्रती पनला प्रभां ध्यायता नृणां श्रीमुखीं शवासनगतां श्री सर्वदा सम्पदः गुञ्जानिर्मितहारभूषितकुचां सत्यैवनुल्लासिनीम् हस्ताभ्यां मृकपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नॄनां श्रीमुखीं शवासनगतां श्री सर्वदा सम्पदः गुञ्जानिर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नृनां श्रीमुखीं शवासनगतां श्री सर्वदा सम्पदः गुञ्जानिर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यां मृकपालख्गलतिके रम्ये मुदा बिवृतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नूनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः गुञ्जा सत्यैव सत्यैवनुल्लासिनीं हस्ताभ्यां मृकपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नूनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः गुञ्जा निर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकफालख्गलतिके रम्ये मुदा बिव्रती रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नॄनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः गुञ्जानिर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नॄनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः कुञ्जानिर्मितहारभूषितकुचां सत्यैवनुल्लासिनी हस्ताभ्यामृकफालकड्गलतिके रम्ये मुदा बिव्रती रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नॄनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः कुञ्जा निर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नूनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः गुञ्जा निर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकपालख्गलतिके रम्ये मुदा बिभ्रती रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नॄनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः गुञ्जा निर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नॄनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः गुञ्जा सत्यैव सत्यैवनुल्लासिनीं हस्ताभ्यामृकफालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नॄनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः गुञ्जा सत्यैव सत्यैवनुल्लासिनीं हस्ताभ्यां मृगपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नृनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः कुञ्जानिर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नॄनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः गुञ्जा निर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नॄनां श्रीमुखीं शवासनगतां सम्पदः गुञ्जा निर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नूनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः गुञ्जा निर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकफालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नूनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः गुञ्जा सत्यैव सत्यैवनुल्लासिनीं हस्ताभ्यां रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नूनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः कुञ्जानिर्मितहारभूषितकुचां सत्यैवनुल्लासिनीं हस्ताभ्यामृकपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नृनां श्रीमुखीं शवासनगतां सर्वदा सम्पदः गुञ्जा सत्यैव सत्यैवनुल्लासिनीं हस्ताभ्यां मृगपालख्गलतिके रम्ये मुदा बिव्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायतां नूनां श्रीमुखीं शवासनगतां सम्पदः